हरे कृष्णा। नाउ लेट अस रिसाइट दिस भगवद गीता चैप्टर नंबर 8 श्लोकास। अर्जुन उवाच किं तद्ब्रह्म किं आध्यात्मं किं कर्म पुरुषोत्तम आदिभूतं च किं प्रोक्तं आदिदैवं किमुच्यते आदियज्ञ कथं होत्रा देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावो अध्यात्ममुच्यते भूताभावोद्भव करो विसर्ग कर्म संहिता। आदिभूतं क्षरो भावा पुरुषश्चादिदैवतम् आदियज्ञोऽहम् एवत एवत्रा देह देहावृतं वरा अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं या प्रयाति समद्भावं याति आस्ति अत्र संशयः। यं यं वापि स्मरन् भावं तजन्त्यन्ते कलेवरं तं तम् एवैति कौन्तेया सदा तद्भावभाविताः। तस्मात् सर्वेषु कालेषु मामनुस्मर युद्ध च मय्यर्पितमनो बुद्धिर्मामे वेष्यसि असंशयः। अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन्। कविं पुराणां मनुषाशितानां कविं पुराणामनुशासितारां मनोरनियाम् अनुस्मरेद्या सर्वस्य दातारमचिन्त्यरूपम् आदित्यवर्णं तमसा परस्तात्। प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव ब्रूवोर्मध्य प्राणम् अवेश्य सम्यक् सतं परं पुरुषम् उपैति दिव्यम्। यदक्षरं वेदविधो विदन्ति विशन्ति यद्यतयो वीतरागः यदिच्छन्तो ब्रह्मचार्यं चरन्ति तत्ते पदं सङ्ग्रहेण प्रवेक्षेन् सर्वद्वारानि संयम्य मनो हृदि निरुद्ध च मूर्ध्यनि आध्यात्मनः प्राणम् आस्थितो योगधारणाम्। ओमिति एकाक्षरं ब्रह्म व्याहारं मामनुस्मरन् या प्रयाति त्यजं देहं स याति परमं गतिम्। अनन्यचेतसा सततं यो मां स्मरति निश्यसः तस्याहं सुलभा पार्थ नित्ययुक्तस्य योगिनः। मामुपेत्या पुनर्जन्म दुःखालयम् अशाश्वतं नाप्नुवन्ति महात्मनः संसिद्धिं परमां गताः। आ ब्रह्म भुवनार्लोका पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेया पुनर्जन्म न विद्यते। सहस्रायुगपर्यन्तम् अहर्यद्ब्राह्मणो विदुः रात्रिं युगसहस्रान्तं देहो रात्राविदो जनः। अव्यक्ताद्व्यक्तसर्वसः प्रभवन्ति अहर् आगमे रात्रि आगमे प्रलीयन्ते तत्रैवाव्यक्तसम्यके। भूतग्राम स एवायं भूत्वा भूत्वा प्रलीयते रात्रि आगमे अवसा पार्थ प्रभावति अहर् आगमे। परस्तस्मास्तु भावन्यो व्यक्तो व्यक्ता सनातनः या स सर्वेषु भूतेषु नाश्यस्तु न विनश्यति। अव्यक्तोऽक्षर इति उक्तस्तं माहो परमं गतं यं प्राप्य न निवर्तन्ते तद्धामं परमं मम। पुरुषा सा परः पार्था भक्त्या लब्धस्तु अनन्यां यस्यान्तस्तानि भूतानि येन सर्वम् इदं ततं यत्र काले च अनावृत्तम् आवृत्तं चैव योगिनः। प्रयातयान्ति तं कालं वक्ष्यामि भारतर्षभ। अग्निर्ज्योतिरः शुक्ला सन्मास उत्तरायणं तत्र प्रयात गच्छन्ति ब्रह्म ब्रह्माविदो जनः। भूमो रात्रि तथा कृष्ण सन्मासा दक्षिणायनं
तत्र छाद्रम असंज्योतिर्योगी प्राप्य निवर्तते शुक्ल कृष्णे गति एते योग जगता शाश्वते मते एकया जाति अनावृत्तिम अन्यया वृत्तते पुनः नैते पार्थजानम योगी मुह्यन्ति कश्चन तस्मा सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपेषु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परमं स्थानमवैति चाद्यम् हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. Thus ends the recitation of Bhagavad Gita chapter number 8.